लवक्त्राभ्यं धृतशेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्रपाणिं चेतसिमही श्रीयोगपीठविन्यस्तव्यत्यस्तचरणाम्बुजं धरार्यभयमुद्राक्ष मालापट्टिकया युतम् पारिजाततरोर्मूलवासिनं वनवासिनं पश्चिमाभिमुखं बालं नृहारेर्ध्यानसंस्थितं सर्वाभीष्टप्रदं नृणां हनुमन्तमुपास्महे स्थानानामुत्तमं स्थानम् किं स्थानं वदमि पितः ब्रह्मोवाच ब्रह्मान्पुरा विवादो भून्नारायणकपीशयोः तत्तेहं सम्प्रवक्ष्यामि सावधानमना शृणु एकमासाद्वरदः साक्षात् द्विमासाद्रङ्गनायकः मासार्धेन प्रवक्ष्यामि तदा वै वेङ्कटेश्वरः अर्धमासेन दास्यामि कृतं तु परमं రామ భక్ జితేంద్రియటివ కామ్యా కామదాత భ శచక్ర ప్రదోయేన ప్రదశ్యామిరే పదం ఘటికాచల సంస్థా ఘటికా వసతి समुत्तः सर्वलोकेषु वायुपुत्रप्रसादतः ब्रह्मतीर्थस्य निकटे राघवेन्द्रस्य सन्निधौ वायुपुत्रं समालोक्य न भयं विद्यते नरे तस्माद्वायुसुतस्थानं पवित्रमतिदुर्लर्भम् पूर्वाब्धेः पश्चिमे भागे दक्षिणाब्धेस्तदोत्तरे दक्षिणे भागे पर्वते घटिकाचले तत्रैव ऋषयः सर्वे तत्तस्य प्यन्तिसादरं पञ्चाक्षरमहामन्त्रं द्विषट्कञ्चद्विजातिना नाम मन्त्रं तत श्रीमान् स्त्रीसूत्राणामुदाकृतं तत्र स्नात्वा ब्रह्मती न त्वा तं वायुमन्दिरे वायुपुत्रं भजे नित्यं सर्वारिष्टविवर्जितः सेवते मण्डलं नित्यं तथा वैश्यमण्डलं वाचितं विन्दते नित्यं वायुपुत्रप्रसादतः तस्मात् त्वमपि घटिकाचले कथं वासः प्रकर्तव्यो घटिकाचलमस्तके केन मन्त्रेण बलवान् आञ्जनेय प्रसीदति विधानं तस्य मन्त्रस्य ओमं चैव विशेषतः कियत्कालं तत्र वासं कर्तव्यं तन्ममावदा वद ब्रह्मतीर्थे ततस्नत्वा हनुमत्सम्मुखे स्थितः द्वादशाक्षरमन्त्रन्तु नित्यमष्टसहस्रकं जपे नियमतः शुद्धस्त भक्तस्तु परायणः निराहारः पलाहारो ब्रह्मचर्यव्रते स्थितः मण्डलं तत्र भक्तियुक्तेन चेतसा ध्यानश्लोकं प्रवक्ष्यामि शृणुनारदतत्त्वतः तमञ्जनानन्दमिन्दुबिम्बनिबाननं सुन्दरमप्रमेयं सीतासुतं सूक्ष्मगुणस्वदेहं श्रीरामपादार्पणचित्तवृत्तिम् एवं ध्यात्वा सदा भक्त्या त्वत्पादजलजं मुदा चतुर्धांसेन होमं वा कर्तव्यं पायसेन च विधियुक्तस्तु विदित्वा घटिकाचलं जगामजयमन्विच्छ इन्द्रियाणां महामनाः एवं नियमयुक्तः सन् यः करोति हरे प्रियं विजयं विन्दते देहि वायुपुत्रप्रसादतः अतिपाटलवक्त्राभ्यं धृतहे आञ्जनेयं शङ्खचक्रपाणिं चेतसिमही श्रीयोगपीठविन्यस्तव्यत्यस्तचरणाम्बुजं धरार्यभयमुद्राक्ष मालापट्टिकया युतं पारिजाततरोर्मूलवासिनं वनवासिनम् पश्चिमाभिमुखं बालं नृहारेर्ध्यानसंस्थितं सर्वाभीष्टप्रदं नृणां हनुमन्तमुपास्महे स्थानानामुत्तमं स्थानं किं स्थानं वदमि पितः <laughs> ब्रह्मोवाच ब्रह्मान् पुरा विवादो भून्नारायणकपीशयोः तत्तेहं सम्प्रवक्ष्यामि सावधानमना शृणु एकमासाद्वरदस् साक्षात् द्विमासाद्रङ्गनायकः मासार्धेन प्रवक्ष्यामि तथा वै वेङ्कटेश्वरः अर्धमासेन दास्यामि कृतं तु परमं शिवं घटिकाचलसंस्थानघटिकाचलवल्लभः हनुमानञ्जनासूनु रामभक्तो जितेन्द्रियः घटिकादेवकाम्यानां कामदाता भवाम्यहम् येन प्रदर्शामि हरे पदं घटिकाचलसंस्थाने घटिकां वसते यदि समुक्तः सर्वलोकेषु वायुपुत्रप्रसादतः ब्रह्मतीर्थस्य निकटे राघवेन्द्रस्य सन्निधौ वायुपुत्रं समालोक्य न भयं विद्यते नरे तस्माद्वायुसुतस्थानं पवित्रमतिदुर्लर्भं पूर्वाब्धेः पश्चिमे भागे दक्षिणाब्धेस्तदोत्तरे दक्षिणे भागे पर्वते घटिकाचले तत्रैव ऋषयः सर्वे तत्तस्य प्यन्तिसादरम् पञ्चाक्षरमहामन्त्रं द्विषट्कञ्चद्विजातिना नाम मन्त्रं ततः श्रीमान् स्त्रीसूत्राणामुदाहृतम् तत्र स्नात्वा ब्रह्मतीते ते न त्वा तं वायुमन्दिरे वायुपुत्रं भजे नित्यं सर्वारिष्टविवर्जितः सेवते मण्डलं नित्यं तथा वैश्यर्थमण्डलम् चितं विन्दते नित्यं वायुपुत्रप्रसादतः तस्मात् त्वमपि निवासं घटिकाचले कथं वासः प्रकर्तव्यो घटिकाचलमस्तके केन मन्त्रेण बलवान् आञ्जनेय प्रसीदति विधानं तस्य मन्त्रस्य होमं चैव विशेषतः कियत्कालं तत्र वासं कर्तव्यं तन्ममावदा। वदा <laughs> ब्रह्मतीर्थे ततस्नत्वा हनुमत्सम्मुखे स्थितः द्वादशाक्षरमन्त्रन्तु नित्यमष्टसहस्रकम् जपे नियमतः शुद्धस्त भक्तस्तु परायणः निराहारः पलाहारो ब्रह्मचर्यव्रते स्थितः मण्डलं तत्र वस्तव्यं भक्तियुक्तेन चेतसा ध्यानश्लोकं प्रवक्ष्यामि नारदतत्त्वतः तमञ्जनानन्दमिन्दुबिम्बनिभाननं सुन्दरमप्रमेयं सीतासुतं सूक्ष्मगुणस्वदेहं श्रीरामपादार्पणचित्तवृत्तिं एवं ध्यात्वा सदा भक्त्या त्वत्पादजलजं मुदा चतुर्धांसेन होमं वा कर्तव्यं पायसेन च विधिना विधियुक्तस्तु विदित्वा घटिकाचलं जगामजयमन्विच्छ इन्द्रियाणां महामनाः एवं नियमयुक्तः सन् यः करोति हरे प्रियम् विजयं विन्दते देहि वायुपुत्रप्रसादतः अतिपाटलवक्त्राभ्यं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्रपाणिं चेतसीधीमही श्रीयोगपीठविन्यस्त व्यत्यस्तचरणाम्बुजम् दरार्यभयमुद्राक्ष मालापट्टिकया युतं पारिजाततरोर्मूलवासिनं वनवासिनं पश्चिमाभिमुखं बालं सर्वाभीष्टप्रदं नृणां हनुमन्तमुपास्महे स्थानानामुत्तमं स्थानं किं स्थानं वदमि पितः <laughs> ब्रह्मोवाच ब्रह्मान् पुरा विवादो भून्नारायणकपीशयोः तत्तेहं सम्प्रवक्ष्यामि सावधानमना शृणु एकमासाद्वरदः साक्षात् द्विमासाद्रङ्गनायकः मासार्धेन प्रवक्ष्यामि तथा वै वेङ्कटेश्वरः अर्धमासेन दास्यामि कृतं तु परमं शिवम् हनुमानं हनुमानञ्जनासूनु रामभक्तो जितेन्द्रियः घटिकादेवकाम्यानां कामदाता भवाम्यहं येन प्रदर्शामि हरे पदम् घटिकाचलसंस्थाने घटिकां वसति यदि समुक्तः सर्वलोकेषु वायुपुत्रप्रसादतः ब्रह्मतीर्थस्य निकटे राघवेन्द्रस्य सन्निधौ वायुपुत्रं समालोक्य न भयं विद्यते नरे तस्माद्वायुषुतस्थानं पवित्रमतिदुर्लभं पूर्वाब्धेः पश्चिमे भागे दक्षिणाब्धेस्तदोत्तरे वेङ्कटादक्षिणे भागे पर्वते घटिकाचले तत्रैव ऋषयः सर्वे तप्तस्य प्यन्तिसादरम् पञ्चाक्षरमहामन्त्रं द्विषट् कञ्चद्विजातिना नाम मन्त्रं तत श्रीमान् स्त्रीसूत्राणामुदाकृतं तत्र स्नात्वा ब्रह्मतीते वायुमन्दिरे वायुपुत्रं भजे नित्यं सर्वारिष्टविवर्जितः सेवते मण्डलं नित्यं तथा मंडलं।, मंडलं। वार्जितं विन्दते नित्यं वायुपुत्रप्रसादतः तस्मात् त्वमपि निवासं घटिकाचले कथं वासः प्रकर्तव्यो घटिकाचलमस्तके केन मन्त्रेण बलवान् आञ्जनेय प्रसीदति विधानं तस्य मन्त्रस्य होमं चैव विशेषतः कियत्कालं तत्र वासं कर्तव्यं तन्ममावदा ब्रह्मतीर्थे ततस्नत्वा हनुमत्सम्मुखे स्थितः द्वादशाक्षरमन्त्रन्तु नित्यमष्टसहस्रकं जपे नियमतः शुद्धस्तभक्तस्तु परायणः निराहारः पलाहारो ब्रह्मचर्यव्रते स्थितः मण्डलं तत्र भक्तियुक्तेन चेतसा ध्यानश्लोकं प्रवक्ष्यामि शृणुनारदतत्त्वतः तमञ्जनानन्दमिन्दुबिम्बनिभाननं सुन्दरमप्रमेयं सीतासुतं सूक्ष्मगुणस्वदेहं श्रीरामपादार्पणचित्तवृत्तिम् एवं ध्यात्वा सदा भक्त्या त्वत्पादजलजं मुदा चतुर्धांसेन होमं वा कर्तव्यं पायसेन च विधियुक्तस्तु विदित्वा घटिकाचलं जगामजयमन्विच्छ इन्द्रियाणां महामनाः एवं नियमयुक्तः सन् यः करोति हरे प्रियं विजयं विन्दते देहि वायुपुत्रप्रसादतः इति ब्रह्माण्डपुराणतः श्रीघटिकाचलहनुमस्तोत्रं सम्पू